शाजां शुभदिभौ आदर्श्यमानसङ्कल्पितः अस्य गोत्रोद्भवस्य शाकण्डगोत्रोद्भवस्य सुलोचनादेवी नामधेयत्याः पूर्णामस्य नरेन्द्रकुमारनामधेयस्य सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थाय सहकुटुम्बानाम् गोत्रोद्भवस्य यादगिरीनामधेयस्य सुगन्धनामधेयस्य कृष्णनामधेयस्य रोगारमणीनामधेयस्य सावित्रीनामधेयः అందరూ కూడా నమస్కారం చేసుకొని చెప్పుకోండి. మమ సహ కుటుంబానాం సంపూర్ణ జీవితకాల పర్యంతం సుఖానుభవ సౌఖ్యానుభవ సిద్ధిద్వార కలూగ ప్రత్యక్ష పద్మావతి సమేత ప్రసన్న వెంకటేశ్వర శివరాజరాజేశ్వర स्वामी अनुग्रह प्रसाद सिद्ध कार्तिक मास कार्तिक प्रदोष काल वेंकटेश्वर शिव विष्णु स्वरूप आवाज विष्णवे शिवस्य हृदयं विष्णुः विष्णोऽस्य हृदयः शिवः पार्वतीसमेत शिवनागराधीश्वर स्वामिने नमः वैंकटेश्वराय नमः प्रजापति ध्यानं समर्पयामि आवाहयामि नवरत्नखचित सिंहासनं समर्पयामि पार्वतीं सिद्धाधिपतिं समर्पयामि वस्त्रार्घ्यम् अक्षराणि समर्पयामि यज्ञोपवीतार्घ्यम् अक्षराणि समर्पयामि आभरणानि अक्षराणि समर्पयामि अक्षरपुष्पैर्पूजयामि ओं नमः शिवाय वेणुकुण्डलवाण वेंकटरमण गोविन्द ओम शिवाय नमः नीलमणिकाय नमः शंकराय नमः शोभानाय नमः गजगांगिरे नमः पुष्करलताय नमः सुपरिष्ठाय नमः अंबिकानाथाय सुरसुंदराय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः गुरुपालिकाय नमः भीमाय नमः पुरुषोत्ताय नमः मृगदाय मूर्तये नमः अनीश्वराय नमः सर्वज्ञाय नमः परमात्मने नमः सर्वसूर्याग्निलोचनाय नमः